सदाशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां श्रुति स्मृति पुराणानां आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं श्री गुरुभ्यो नमः। मूक पंचशती मंदस्मित शतकम् बद्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेलीभुवे कामाक्ष्यागणसारपुञ्जरजसे कामद्रुहश्चक्षुषां मन्दारस्तबक प्रभा मदमुषे मंदस्मित ज्योतिषे सद्रीचे नव मल्लिका सुमनसाम नासाग्र मुक्ता मणेहे आचार्याय मृणाल कांड महसाम नैसर्गिकाय द्विषे स्वर्दुन्या सह युद्वने हिमरुचेहे अर्दासनाद्यासिने कामाक्ष्याकास्मितमंजरी दवलिम अद्वैताय तस्मै नमः। कर्पूरद्युति चातुरी मतितराम अल्पीयसीं कुर्वती दौर्भाग्योदयमेव संविदधति दौषाकरीणां त्विषां क्षुल्लानेव मनोज्ञमल्लिनिकरान् पुल्लानपि व्यञ्जति कामाक्ष्या मृदुलस्मितांशुलहरी कामप्रसूरस्तु मे या पीनस्तनमण्डलो परिलसत् कर्पूरलेपायते या नीले क्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यदुनीतरङ्गततिषु व्यालोलहंसायते कामाक्ष्याः शिशिरीकरोत् हृदयं सा मे स्मितप्राचुरी। येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेति मा येषां सन्ततमारुरुक्षति तुला कक्ष्यां शरच्चन्द्रमाः येषामिच्छति कम्बुरप्यसुलभां अन्ते वसत्प्रक्रियां कामाक्ष्या ममतां हरन्तु ममते हासद्विषामङ्कुराः। आशा सीमसु सन्ततं विदधति नैषा करीं व्याक्रियां काषाणामभिमानभङ्गकलना कौशल्यमाबिभ्रती ईशानेन विलोकिता सकुतुकं कामाक्षिते कल्मष क्लेशापायकरी चकास्तिलहरी मन्दस्मितज्योतिषाम्। आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनं कन्दर्पस्य विभो जगत् त्रय जय प्राकट्य मुद्रा निदेहे यस्याश्चामर चातुरीं कलयते रश्मिच्चटा चञ्चला सामन्दस्मित मञ्जरी भवतु नः कामाय कामाक्षिते। शम्भोर्या परिरम्भ संभ्रमविदौ नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिनी कृतमृदु स्यन्दां कलिन्दात्मजां
कल्माशी कुरुते कलंक सुषमां कंठस्थली चुंबिनीं कामाक्ष्यास्मित कंदली भवतु नः कल्याण संदोहिनी जेतुं हारलतामिव स्तन तटीं सज्जग्मुषी संततम् गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपा स्रोतसी लब्धुं विस्मयनीयताम् इव हरम् रागाकुलं कुर्वती मञ्जुस्ते स्मित मञ्जरी भवभयं मत्नातु कामाक्षि मे श्वेतापि प्रकटं निशाकररुचां मालिन्यमातन्वती शीतापि स्मरपावकं पशुपतेः संदुक्षयन्ति सदा स्वाभाव्याददराश्रितापि नमतां उच्चैर्दिशन्ति गतिं कामाक्षि स्फुटमन्तरा स्फुरतु नः त्वन्मन्दहासप्रभा वक्त्रश्री सरसी जले तरलित ब्रूवल्लि कल्लोलिते कालिं न ददती कटाक्षजनुषा माधुव्रतीं व्यापृतिं निर्निद्रामलपुण्डरीककुहना पाण्डित्यमाबिभ्रती कामाक्ष्याः स्मितचातुरी मम मनः कातर्यमुन्मूलयेत् नित्यं बाधितबन्धुजीवमदरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य चतिर स्कर्तारमप्याश्रिता या वै मल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्ष्या हृदयं प्रसादयतु मे सामन्दहासप्रभा द्रुह्यन्ती तमसे मुहुः कुमुदिनी साहायमाबिभ्रती यान्ति चन्द्रकिशोरशेखरवपुः सौदाङ्गणे प्रेङ्कणम् ज्ञानाम्बोनिधि वीचिकां सुमनसां कूलङ्कषां कुर्वती कामाक्ष्याः स्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवदातु कर्दमरुचा कल्माशतां बिभ्रती हंसौदैरिव कुर्वती परिचितिं हारीकृतैर्मौक्तिकैः वक्षो जन्म तुषारशैलकटके सञ्चारमातन्वती कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथी भासते कम्बोर्वंशपरम्परा इव कृपा सन्तानवल्ली भुवः सम्पुल्लस्तबका इव प्रसुमरा मूर्ता प्रसादा इव वाक्पीयूषकणा इव त्रिपतगा पर्याय भेदा इव ब्राजन्ते तव मन्दहासकिरणाः काञ्चीपुरी नायिके वक्षोजे गणसारपत्ररचना भङ्गीसपत्नायिता कण्ठे मौक्तिकहारयष्टिकिरण व्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्बपल्लवपुटे प्रेङ्कत्प्रसूनायिता
कामाक्षि स्फुरता मदीय हृदये त्वन्मन्दहास प्रभा येषां बिन्दुरिवोपरि प्रचलितः नासाग्रमुक्ता मणिः येषां दीनयिवादिकण्ठमयते हारः करालम्बणम् येषां बन्धुरिवोष्टयोररुणिमा दत्ते स्वयं रञ्जनम् कामाक्ष्याः प्रभवन्तु ते मम शिव उल्लासाय हासाङ्कुराः याजाड्याम्बुनिधिं क्षिणोति भजतां वैरायते कैरवैः नित्यं यां नियमेन याचयत ते कर्तुं त्रिनेत्रोत्सवम् बिम्बं चान्द्रमसञ्च वञ्चयति या गर्वेण सा तादृशी कामाक्षिस्मितमञ्जरी तव कथं ज्योत्स्नेत्यसौ कीर्त्यते आरूढारभसात्पुरपुररिपोः आश्लेषणोपक्रमे याते मातरुपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् वोष्टौ वेपयति ब्रुवौ कुटिलयति आनम्रयत्याननम् तां वन्दे मृदुहासपूरसुषमाम् एकाम्रनाथप्रिये वक्त्रेन्द्रोस्तव चन्द्रिकास्मिततिर्वल्गुस्फुरन्ति सतां स्याचेद्युक्तमिदं च कोरमनसां कामाक्षि कौतूहलम् एतच्चित्रमहर्निशं यदधिकां येषा रुचिं गाहते बिम्बोष्टद्युमणि प्रभा स्वपि चयद् बिम्बोकमालम्बते सादृश्यं कलशाम्बुदेर्वहति यत् कामाक्षि मन्दस्मितम् शोभामोष्टरुचाम्बविद्रुमभवम् एतद्भिदाम्ब्रूमहे एकस्मादुदितं पुरा किल पपौ शर्वपुराणपुमान् एतन्मद्यसमुद्भवं रसयते माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका पत्रश्रीजुषि चञ्चलास्मितरुचः कामाक्षि ते कोमलाः सन्ध्यादिदितिरञ्जिता इव मुहुः सान्द्राधरज्योतिषा व्यालोलामलशारदा भ्रशकल व्यापारमातन्वते क्षीरं दूरत एव तिष्ठतु कथं वैमल्यमात्रादिदं मातस्ते सह पाटवीतिमयतां मन्दस्मितैर्मञ्जुलैः किं चेयन्तु बिदास्ति दोहनवशात् एकं तु सञ्जायते कामाक्षि स्वयमर्तितं प्रणमताम् अन्यत्तु दोदुह्यते कर्पूरैरमृतैर्जगज्जननिते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियं श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ्मम तापशान्तिविधये
किं देवि मन्दायते मध्ये गर्भितमञ्जुवाक्यलहरीम् आद्विजरीशीतला मन्दारस्तबकायते जननिते मन्दस्मितां शुच्चटा यस्या वर्धयितुं मुहुर्विकसनं कामाक्षि कामद्रुहः वल्गुर्वीक्षणविभ्रमव्यतिकरः वासन्तमासायते बिम्बोष्टद्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्चटा कल्याणं गिरिसार्वभौमतनये कल्लोलयत्वाशु मे पुल्लन्मल्लिपि नद्दहल्लकमये मालेवयापेशला श्रीकाञ्चीश्वरि मारमर्दितुः उरो मध्ये मुहुर्लम्बते बिभ्राणा शरदभ्रविभ्रमदशां विद्योतमानाप्यसो कामाक्षिस्मितमञ्जरी किरति ते कारुण्यदारारसम् आश्चर्यं शिशिरीकरोति जगते आलोक्य चैनामको कामं केलति नीलकण्ठहृदयं कौतूहलान्दोलितं प्रेङ्कत्प्रौढकटाक्षकुञ्जकुहरेषु अत्यच्च गुच्चायितं वक्त्रेन्दुच्च विसिन्धुवीचिनिचये पेणप्रताणायितं नैरन्तर्य विजृम्भितस्तनतटे नैचोलपट्टायितं कालुष्यं कबलीकरोतु मम ते कामाक्षि मन्दस्मितम् पीयूषं तव मन्तरस्मितमिति व्यर्थैव सापप्रता कामाक्षि ध्रुवमीदृशं यदि भवेत् एतत् कथं वा शिवे मन्दारस्य कतालवं न सहते मत्नाति मन्दाकिनी इन्दुं निन्दति कीर्तितेऽपि कलशी पातोदिमीष्यायते विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमाः विख्यातो मदनान्तकेन मुकुटी मध्ये च सम्मान्यताम् आकिं जातमनेन हाससुषमाम् आलोक्य कामाक्षिते कालङ्कीमवलम्बते खलु दशां कल्माषहीनोऽप्यसौ चेतःशीतलयन्तु नः पशुपतेः आनन्दजीवा तवः नम्राणां नयनाद्वसीमसु शरच्चन्द्रा तपोपक्रमाः संसाराख्य सरोरुहाकर कलिकारे तुषारोत्कराः कामाक्षि स्मर कीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः कर्मौगाख्यतमः कचाकचिकरान् कामाक्षि सञ्चिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमं करानङ्कुरान् ये वक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्बोरुह द्वेषो दोषणचातुरीमिव तिरस्कर्तुं परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये
కూలంకషం మంగళం కుందస్పర్దన చుంచవస్తవ శివే మందస్మిత ప్రక్రమాః ఏకామాక్షి సమస్త సాక్షి నయనం సంతోషయంతీశ్వరం కర్పూర ప్రకరా ఇవ ప్రసృమరాః పుంసామసాధారణాః కమ్రేణ స్నపయస్వ కర్మ కుఫనా చోరేణ మారాగమ వ్యాఖ్యాశిక్షణ దీక్షితేన విదుషాం అక్షీణ లక్ష్మీ పుషా కామాక్షి స్మిత కందలేన కలుష స్ఫోట క్రియా చుంచునా కారుణ్యామృత వీచికా విహరణ ప్రాచుర్య దుర్యేణ మాం త్వన్మందస్మిత కందలస్య నియతం కామాక్షి శంకా మహే బింబః కశ్చన నూతన ప్రచలితః నైషాకరః శీకరః కించ క్షీరపయోనిధి ప్రతినిధిః స్వర్వాహినీ వీచికా బింబో కోపి విడంబ ఏవ కుహనా మల్లీమ తల్లి రుచః దుష్కర్మార్కణి సర్గ కర్కశమః సంపర్క తప్తం మిలత్ పంకం శంకర వల్లభీ మమ మనః కాంచీపురాలంక్రియే అంబ త్వన్మృదులస్మితామృతరసే మంగ్త్వా విదూయవ్యతాం ఆనందోదయ సౌదశృంగపదవీం ఆరోడుమాకాంక్షతీ నమ్రాణాం నగరాజశేఖరసుతే నాకాలయాణాం పురః కామాక్షి త్వరయా విపత్ ప్రశమణే కారుణ్యదారా కిరణ్ ఆగచ్చంతమనుగ్రహం ప్రకటయన్ ఆనందబీజాని తే నాసీరే మృదుహాస ఏవ తనుతే నాతే సుదాశీతలః కామాక్షి ప్రతమాణ విభ్రమణిదిః కందర్పదర్ప ప్రసూః ముగ్ధస్తే మృదుహాస ఏవ గిరిజే ముష్ణాతు మే కిల్బిషం యం ద్రష్టుం విహితే కరగ్రహవుమే శంభుస్త్రపామీలితం స్వైరం కారయతి స్మ తాండవ వినోద్ ఆనందినా తండునా క్షుణ్ణం కేనచిదేవ ధీర మనసా కుత్రాపి నానా జనైః కర్మ గ్రంథి నియంత్రితైర సుగమం కామాక్షి సామాన్యతః ముగ్ధై ద్రష్టుమశక్యమేవ మనసా మూఢస్య మే మౌక్తికం మార్గం దర్శయతు ప్రదీప ఇవ తే మందస్మిత శ్రీరియం జ్యోత్స్నా కాంతిభిరేవ నిర్మలతరం నైషాకరం మండలం హంసైరేవ శరద్విలాస సమయే వ్యాకోచమంబోరుహం స్వచ్ఛైరేవ వికస్వరైరుడుగణైః కామాక్షి బింబం దివః పుణ్యైరేవ మృదుస్మితైస్తవ ముఖం పుష్ణాతిశోభాబరం మాణగ్రంథి విదుంతు దేన రభసాత్ ఆస్వాద్యమానేనవ ప్రేమాడంబర పూర్ణిమా హిమకరే
कामाक्षिते तत्क्षणम् आलोक्य स्मित चंद्रिकां पुनरिमां उन्मीलनं जग्मुषेम चेतशीलयते चकोर चरितं चंद्रार्धचूडामणेः कामाक्षिस्मित मंजरीं तव भजे यस्यास्त्विषामंकुरान् आपीनस्तनपानलालसतया निःशङ्कमङ्कीशयः ऊर्ध्वं वीक्ष्य विकर्षति प्रसृमरान् उद्दामया शुण्डया सूणुस्तेभिः शङ्कयाशु कुहना दन्तावलग्रामणीः गाढाश्लेष विमर्द संभ्रमवशाद् उद्दाम मुक्ता गुण प्रालंबे कुच कुंभयोर्विगलिते दक्ष द्विषो वक्षसि या सक्येन पिनह्यति प्रचुरया बासा तदीयां दशां सामे केलतु काम कोटि हृदये सांद्रस्मितां शुच्चटां मंदारे तव मंतरस्मित रुचां मात्सर्यमालोक्यते कामाक्षि स्मर शासने च नियतः रागोदयो लक्ष्यते चांद्रेशोद्युति मंजरीषु च महान् द्वेषांकुरो दृश्यते शुद्धानां कथमीदृशी गिरिसुते अशुद्धा दशा कथ्यताम् पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मत्यते माहेशैश्च जटाकलापणिगडैः मन्दाकिनी नह्यते शीतांशु परिभूयते च तमसा तस्मादने तादृशी कामाक्षिस्मित मंजरी तव वचः वैदग्ध्यमुल्लंगते आशंके तव मंदहासलकरीं अन्यादृशीं चंद्रिकां एकां रेशकुटुम्बिनी प्रतिपदं यस्य प्रभासंगमे वक्षो जाम्बुरुखेन ते रचयतः काञ्चिद्दशां कौड्मलीं आस्याम्बोरुखमम्ब किञ्च शनकैः आलम्बते पुल्लताम् आस्तीर्णादर कांति पल्लव चये पातं मुहुर्जग्मुषी मारद्रोहिणी कंदल स्मर शर ज्वाला बलिर्व्यंजति निंदन्ति गण सारहार वलय ज्योत्स्ना मृणालाणिते कामाक्षिस्मित चातुरी विरहिणी रीतिं जगाहेतराम् सूर्यालोकविदौ विकासमधिकं यान्ति हरन्ति तमस् सन्दोहं नमतां निजस्मरणतः दोषाकरद्वेषिणी निर्यान्ति वदनारविन्दकुहरान् निर्दूतजाट्यानृणां श्रीकामाक्षि तव स्मितद्युतिमयी चित्रीयते चन्द्रिका कुण्टी कुर्युरमी कुबोधघटनां अस्मन्मनोमातिनी श्रीकामाक्षि शिवंकरास्तव शिवे श्रीमन्दहासाङ्कुराः ये तन्वन्ति निरन्तरं तरुणिम स्तम्भेरमग्रामणी
कुंभद्वंद्व विडंबिनी स्तनतटे मुक्ताकुताडंबरम प्रेंकंत शरदंबुदाइव शनैहि प्रेमानिलैहि प्रेरिताः मज्जन्तो मदनारिकंठसुषमा सिन्धौ मुहुर्मन्तरम् श्रीकामाक्षि तव स्मितांशु निकराः श्यामाय मानश्रियः नीलाम्बोदरणैः पुनीं ततयितः निर्निद्रयन्त्यञ्जसा व्यापारं चतुराननैकविहृतौ व्याकुर्वती कुर्वती रुद्राक्षग्रहणं महेशि सततं वागूर्मिकल्लोलिता उत्पुल्लं धवलारविन्दमदरी कृत्यस्फुरन्ती सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा कर्पूरद्युतितस्करेण महसा कल्माशयत्याननम् श्रीकाञ्चीपुरनायिके पतिरिव श्रीमन्दहासोपिते आलिङ्गत्यतिपीवरां स्तनतटीं बिम्बादरं चुम्बति प्रौढं रागभरं व्यनक् मनसः धैर्यं दुनीतेतराम् वैषद्येन च विश्वतापहरण क्रीडापटीयस्तया पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सवोत्पादने कामाक्षी स्मितकन्दलैस्तव तुलाम् आरोडुमुद्योगिनी ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्नादशां लावण्याम्बुजिनी मृणालवलयैः शृङ्गारगन्धद्विप ग्रामण्यश्रुतिचामरैस्तरुणिम स्वाराज्यतेजोऽङ्कुरैः आनन्दामृतसिन्धुवीचिपृषतैः आस्याब्जहंसैस्तव श्रीकामाक्षि मताणमन्दहसितैः मत्कं मनः कल्मषम् उत्तुङ्गस्तनमण्डलीपरिचलन् माणिक्यहारचटा चञ्चच्चोणिमपुञ्जमद्यसरणिं मातःपरिष्कुर्वती या वै दग्ध्यमुपैति शङ्करजटा कान्तारवाटीपतत् स्वर्वापि पयसस्मितद्युतिरसौ कामाक्षिते मञ्जुला सन्नामैकजुषा जनेन सुलभं संसूचयन्ती शनैः उत्तुङ्गस्य चिरादनुग्रहतरः उत्पत्स्यमानं फलम् प्रातं येन विकस्वरा कुसुमवत् प्रागल्भ्यमव्येयुषी कामाक्षिस्मितचातुरी तव मम क्षेमं करी कल्पतां दानुष्काग्रसरस्य लोलकुटिल ब्रूलेकया बिभ्रतः लीला लोकशिली मुखं नववयः साम्राज्यलक्ष्मी पुषः जेतुं मन्मतमर्दिनं जननिते कामाक्षि हासस्वयं वल्गुर्विभ्रम भूभृतो वितनुते सेनापतिप्रक्रियाम्
यन्ना कंपत काल कूट कबली कारे चुचुंबे नय ग्लान्या चक्षुषि रूषितान लशिके रुद्रस्य तत्तादृशं चेतो यत् प्रसभं स्मरज्वरशिके ज्वालेन लेलिह्यते तत्कामाक्षि तव स्मितांशु कलिका हेलाभवं प्राभवं संभिन्नेव सुपर्वलोकतटिनी वीचीचयैर्यामुनैः सम्मिश्रेव शशाङ्कदीप्तिलहरी नीलैर्महानीरदैः कामाक्षिस्फुरिता तव स्मितरुचिः कालाञ्जनस्पर्धिना कालिम्नाकच रोचिषां व्यतिकरे काञ्चिद्दशामश्नुते जानीमो जगदीश्वर प्रणयिनी त्वन्मन्दहास प्रभां श्रीकामाक्षि सरोजिनीमभिनवः येषा यतः सर्वदा आस्येन्दोरवलोकने पशुपतेः अभ्येति सम्पुल्लतां तन्द्रालुस्तदभाव एव तनुते तद्वैपरीत्यक्रमम् यान्ति लोहितिमानमभ्रतटिनी धातुच्चटाकर्दमैः भान्ति बालकवस्तिमालिकिरणैः मेघावलीशारदी बिम्बोष्टद्युतिपुञ्जचुम्बनकला शोणायमानेन ते कामाक्षिस्मितरोचिषा समदशा आरोढुमाकाङ्क्षते श्रीकामाक्षि मुकेन्दुभूषणमिदं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हिमकरः गच्छेद्यता तिग्मता शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदम् श्वेतं किञ्च तथा यथा मलिनतां दत्ते च मुक्ता मणिः त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपम् सन्तः सन्ततमामणन्त्यमलता तल्लक्षणं लक्ष्यते अस्माकन्न दुणोति तापमधिकं दूणोति नाभ्यन्तरं द्वान्तं तत्कलु दुःखिनो वयमिदं केनेति नो विद्महे नम्रस्य प्रणय प्ररूढकलह छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षिरागेन ते बन्दूकप्रसवश्रियं जितवतः बंहीयसीं तादृशीं बिम्बोष्टस्य रुचिं निरस्य हसित ज्योत्स्ना वयस्यायते मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिनी भूयो दूरत एव दूतमरुतः तत्पालनं तन्वती उद्भूतस्य जलान्तरादविरतं तद्दूरतां जग्मुषी कामाक्षिस्मितमञ्जरी तव कथं कम्बोस्तुलामश्नुते श्रीकामाक्षि तव स्मितद्युतिजरी वैदग्ध्यलीलायितम् पश्यन्तोऽपि निरन्तरं सुविमलं
मान्य जगन्मंडले लोकं हासयितुं किमर्थमनिशं प्राकाश्य मातन्वते मंदाक्षं विरहय्य मंगलतरं मंदारचंद्रादयः क्षीराब्देरपि शैलराजतनये त्वन्मंदहासस्य च श्रीकामाक्षि वलक्ष्मीमोदयनि देहि किञ्चिद्विदाम्ब्रूमहे एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि ददाद्यसौ तु सततं लक्ष्मीं च वागीश्वरीं श्रीकाञ्चीपुररत्नदीपकलिके तान्येव मेनात्मजे चाकोराणि कुलानि देवि सुतरां धन्यानि मन्यामहे कंपातीरकुटुंबचंक्रमकला चुंचूणि चंचूपुटैः नित्यं यानि तव स्मितेन्दुमहसां आस्वादमातन्वते शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रतां दूनयन् नैर्मल्यं परमं गतोऽपि गिरिशं रागाकुलं चारयन् लीलालापपुरःसरोऽपि सततं वाचम्यमान् प्रीणयन् कामाक्षिस्मितरोचिषां तव समुल्लासः कथं वर्ण्यते श्रोणी चञ्चलमेकलामुकरितं लीलागतं मन्तरं ब्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचनं यद्वै दग्ध्यमुखेन मन्मतरिपुं सम्मोहयन्त्यञ्जसा श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्प्ररोहे तव स्फीतश्वेतिमसार्वभौमसरणी प्रागल्भ्यमव्येयुषी चन्द्रोऽयं युवराजतां कलयते चेटीदुरं चन्द्रिका शुद्धा सा च सुधा जरी सहचरी साधर्म्यमालम्बते ज्योत्स्ना किं तनुते पलं तनुमताम् औष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षिरोचिष्णुना सन्तापो विनिवार्यते नववयः प्राचुर्यमङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्दुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्याः स्मितदीदितेर्विशदिमा नैसर्गिको भासते प्राकाश्यं परमेश्वरप्रणयिनी त्वन्मन्दहासश्रियः श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षणीमक्षयाम्
यद्भीत्येव निलीयते हिमकरः मेघो दरीशुक्तिका गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा हे रम्भे च गुहे च हर्षभरितम् वात्सल्यमङ्कुरयत् मारद्रोहिणी पूरुषे सह भुवम् प्रेमाङ्कुरं व्यञ्जयत् आणम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयत् कामाक्षिस्मितमञ्जसा तव कथं खारं मया कथ्यते संक्रुद्धद्विजराजकोप्यविरतं कुर्वन् द्विजैः सङ्गमं वाणी पद्धति दूरगोपि सततं तत्साहचर्यं वहन् अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिं श्रीकामाक्षि तव स्मितामृतरस स्यन्दो मयि स्पन्दताम् श्रीकामाक्षि महेश्वरी निरुपम प्रेमाकुरप्रक्रमम् नित्यं यः प्रकटीकरोति सहजाम् उन्निद्रयन्माधुरीं तत्तादृक् तव मन्दहासमहिमा मातः कथं मानिताम् तन्मूर्नासुरनिम्नगां च कलिकाम् इन्दोश्च तां निन्दति ये माधुर्यविहारमण्डपभुवः ये शैत्यमुद्राकराः ये वै शद्यदशाविशेषसुभगाः ते मन्दहासाङ्कुराः कामाक्ष्या सहजं गुणत्रयमिदं पर्यायतः कुर्वतां वाणी गुम्पणडम्बरे च हृदये कीर्तिप्ररोहे च मे कामाक्ष्या मृदुलस्मितां शुनिकरा दक्षान्तके वीक्षणे मन्दाक्षग्रहिला हि मद्युती मयूकाक्षे परीक्षाङ्कुराः दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुड द्राक्षाभवं वाक्षु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः जात्या शीतशीतलानि मधुराणि एतानि पूतानि ते गाङ्गाणीव पयांसि देवि पटलानि अल्पस्मितज्योतिषां येनः पङ्कपरम्परा मलिनितां एकाम्रनाथप्रिये प्रज्ञानात्सुतरां मदीयदिशणां प्रक्षालयन्तु क्षणा अश्रान्तं परतन्त्रिपशुपतिः त्वन्मन्दहासाङ्कुरैः श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे इन्दुं नाकदुनी च शेखरयते मालाञ्च दत्तेन वैः वैकुण्ठैरवकुण्ठनञ्च कुरुते धूलीचयैर्भास्मनैः श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदं प्रौढप्रेमलता नवीनकुसुमं मन्दस्मितं तावकं मन्दं कन्दलति प्रियस्य वदना लोके समाभाषणे श्लक्ष्णे कुङ्मलति प्ररूढपुलके चाश्लेषणे पुल्लति
किं त्रै स्रोतसमम्बिके परिणतम् स्रोतश्चतुर्थं नव पीयूषस्य समस्ततापहरणम् किं वा द्वितीयं वपुः किं स्वित्विन्निकटं गतं मधुरिम अभ्यासाय गव्यं पयः श्रीकाञ्चीपुरनायक प्रियतमे मन्दस्मितं तावकं भूषावक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवी विभ्रमसन्तते पशुपतेः सौदीदृशां पारणां जीवातुर्मदनश्रियः शशिरुचेः उच्चाटनी देवता श्रीकामाक्षि गिराम भूमिमयते हासप्रभामञ्जरी सूतिष्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः पूर्तिसूक्तिजरीरसस्य लहरी कारुण्यपातो निदेहे वाटी काचन कौसुमी मधुरिम स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी जन्तूणां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुचक नित्योदयं बिभ्रतः श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठात् आलोकेन निहन्युरन्धतमसः तोमस्य मे सन्ततिम् उत्तुङ्गस्तनमण्डलस्य विलसत् लावण्यलीलानटी रङ्गस्य स्फुटमूर्ध्वसीमणिमुहुः प्राकाश्यमव्ययुषी श्रीकामाक्षि तव स्मितद्युतिततिः बिम्बोष्टकान्त्यङ्कुरैः चित्रां विद्रुममुद्रितां वितनुते मौक्तिं वितानश्रियं स्वाभाव्या तव वक्त्रमेव ललितं सन्तोषसम्पादनम् शम्भो किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतम् अम्बोजं स्वत एव सर्वजगतां चक्षुप्रियं भावुकं कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विदं राजते पुम्भिर्निर्मलमानसैर्विदधते मैत्रीं दृढं निर्मलां लब्ध्वा कर्मलयञ्च निर्मलतरां कीर्तिं लभन्ते तरां सूक्तिं पक्ष्मलयन्ति निर्मलतमां यत्तावकाः सेवकाः तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानि देहे आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन् निन्दुं किञ्च विमोहयन् पशुपतिं विश्वार्तिमुच्चाटयन् हिंसत्संस्मृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदीयमानसतमो विद्वेषणे चेष्टताम् क्षेपीय क्षपयन्तु कल्मषभयाणि अस्माकमल्पस्मित ज्योतिर्मण्डलचङ्क्रमास्तव शिवे
कामाक्षी रोचिष्णवः पीड़ा कर्मट कर्म गर्म समय व्यापार तापानल श्रीपातानव हर्ष वर्षण सुधा स्रोतस्विनी शेखराः श्रीकामाक्षितव स्मितैन्दव महः पूरे परिस्पूर्जति प्रौढां वारिदि चातुरीं कलयते भक्तात्मनां प्रातिभं दौर्गत्यप्रसरास्तमपटलिका साधर्म्यमाबिभ्रते सर्वं कैरवसाहचर्यपदवी रीतिं विदत्ते परम् मन्दारादिषु मन्मतारि महिषी प्राकाश्य रीतिं निजां कादाचित् कथया विशङ्क्य बहुशः वैषद्यमुद्रा गुणः श्रीकामाक्षि तदीय सङ्गमकला मन्दी भवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासना वासना इन्दाणे भववीति होत्र निवहे कर्मौघचण्डानिल प्रौढिं न बहुलीकृते निपतितं सन्तापचिन्ताकुलं मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः भाषाया रसनाग्रकेलनजुषः शृङ्गारमुद्रासखी लीलाजातरते सुखेन नियम स्नानायमेनात्मजे श्रीकामाक्षि सुधामयीव शिशिरा श्रोतस्विनी तावकी गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ती मधुरस्मितामरदुनी कल्लोलजालेषु ते नैरन्तर्यमुपेत्य मन्मतमरुल् लोलेषु येषु स्फुटं प्रेमेन्दुः प्रतिबिम्बितो वितनुते कौतूहलं दुर्जटेः चेतक्षीरपयोधिमन्तरचल द्राकाक्यमन्ताचल क्षोभव्यापृतिसम्भवां जननिते मन्दस्मितश्रीसुधां स्वादं स्वादमुदितकौतुकरसा नेत्रत्रयी शङ्करी श्रीकामाक्षि निरन्तरं परिणमत् आनन्दवीचीमयी आलोके तव पञ्चसायकरिपो रुद्धामकौतूहल प्रेङ्कन्मारुतघट्टनप्रचलितात् आनन्ददुग्धाम्बुदेहे काचिद्वीचिरुदञ्चति प्रतिनवा संवित् प्ररोहात्मिका तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा सूक्तिशीलयते किमद्रितनये मन्दस्मिता ते मुकुः माधुर्यागमसम्प्रदायमतवा सूक्तेर्नु मन्दस्मितम् तं कामपि गाहते मम मनः सन्देहमार्गभ्रमिं श्रीकामाक्षि न पारमार्त्यसरणी
స్ఫూర్తౌ నిదత్తే పదం క్రీడాలోల కృపా సరోరుహముఖీ సౌదాంగణేభ్యః కవీ శ్రేణీ వాక్ పరిపాటికామృతజరీ సూతీ గృహేభ్యః శివీ నిర్వాణాంకుర సార్వభౌమ పదవీ సింహాసనేభ్యస్తవ శ్రీకామాక్షి మనోజ్ఞ మందహసిత జ్యోతిష్కణేభ్యో నమః క్రీడాలోల కృపా సరోరుహముఖీ సౌదాంగణేభ్యః కవీ శ్రేణీ వాక్ పరిపాటికామృతజరీ సూతీ గృహేభ్యః శివీ నిర్వాణాంకుర సార్వభౌమ పదవీ సింహాసనేభ్యస్తవ శ్రీకామాక్షి మనోజ్ఞ మందహసిత జ్యోతిష్కణేభ్యో నమః ఆర్యామేవ విభావయన్ మనసి యః పాదారవిందం పురః పశ్యన్నారభతి స్తుతిం సనియతం లబ్ధ్వా కటాక్షచ్చవిం కామాక్ష్యా మృదులస్మితాంశులహరీ జ్యోత్స్నా వయస్యాన్వితాం ఆరోహత్య పవర్గ సౌదవలభీం ఆనందవీచీమయీ ఆర్యామేవ విభావయన్ మనసి యః పాదారవిందం పురః పశ్యన్నారభతి స్తుతిం సనియతం లబ్ధ్వా కటాక్షచ్చవిం కామాక్ష్యా మృదులస్మితాంశులహరీ జ్యోత్స్నా వయస్యాన్వితాం ఆరోహత్య పవర్గ సౌదవలభీం ఆనందవీచీమయీ ఇతి మందస్మితశతకం సంపూర్ణం శ్రీగురుభ్యో నమః.